नमस्सर्वेभ्यः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। मम नाम शिवांशु गोस्वामी। अहं शिक्षाशास्त्री प्रथम वर्षे अध्ययनरतोऽस्मि। अद्य अहम् अधिगम आकलन विषयान्तर्गते कथावाचनद्वारा संस्कृत मूल्यांकनम् इति प्रदत्त विषयमवलम्ब्य विवक्ष्यामि। कथावाचनं संस्कृत शिक्षणस्य अत्यन्तं महत्वपूर्णं साधनम् अस्ति। अनेन माध्यमेन न केवलं शिक्षणं रोचकं भवति, अपितु छात्राणां भाषाज्ञानस्य सम्यक् मूल्यांकनम् अपि सुलभतया क्रियते। कथावाचनद्वारा संस्कृत मूल्यांकनम् इति विधि छात्राणां श्रवणवाचन तथा बोधनकौशलानां समन्वितं परीक्षणं करोति। प्रथमं कथावाचनस्य स्वरूपं ज्ञातव्यं। कथावाचनं नाम कथायाः स्पष्टतया शुद्धतया भावपूर्वकं च प्रस्तुतीकरणं। छात्राः यथा कथां पठन्ति तथा वदन्ति, तदा ते संस्कृतभाषायाः प्रयोगं स्वाभाविकरूपेण कुर्वन्ति। एतेन तेषां शब्दज्ञानं, व्याकरणबोधः तथा वाक्यरचनाशक्तिः विकसिताः भवन्ति। मूल्यांकनदृष्ट्या कथावाचनं बहु उपयोगी अस्ति। शिक्षकः छात्राणाम् उच्चारणशुद्धतां परीक्षितुं शक्नोति। संस्कृते उच्चारणस्य विशेषमहत्त्वम् अस्ति। कथावाचनसमये छात्राणां शब्दोच्चारणं, वर्णोच्चारणं तथा स्वरलयः सूक्ष्मतया निरीक्ष्यते। तथा च द्वितीयं, छात्राणां कक्षायाः अर्थं सम्यक् ज्ञातवान् इति सूचयति। तृतीयम्, अभिव्यक्तिशक्तिः अपि अस्य माध्यमेन विकसितुं परीक्षितुं च शक्यते। छात्राः यदा उचितभावेन कथा प्रस्तुतयन्ति तदा तेषाम् आत्मविश्वासः वर्धते। कथावाचनं छात्रेषु सार्वजनिकभाषणकौशलम् अपि वर्धयति। चतुर्थं, धाराप्रवाहः, अर्थात् छात्राः कथां विना विघ्नेन कथयितुं शक्नोति वा इति अपि मूल्यांकनस्य एकः महत्त्वपूर्णः पक्षः अस्ति। कथावाचनस्य प्रक्रिया अपि सरला अस्ति। शिक्षकः छात्रेभ्यः लघुकथां चयनं कृत्वा ददाति। छात्राः तां पठित्वा अभ्यासं कुर्वन्ति तथा कक्षायां प्रस्तुतयन्ति। शिक्षकः पूर्वनिर्धारित मापदण्डानुसारम् अङ्कनं करोति। एते मापदण्डाः उच्चारण शुद्धता, स्वरलयतालः, अर्थबोधः, अभिव्यक्तिः तथा प्रवाहः इति भवन्ति। अस्य विधेः अनेकाः लाभाः सन्ति। प्रथमं, छात्राणां संस्कृतभाषायां रुचिः वर्धते। द्वितीयं, शिक्षणप्रक्रिया रोचकत्वं प्राप्नोति। तृतीयं, छात्राणां समग्रभाषिकविकासः भवति। ते श्रवण, वाचन, लेखन इत्येषु सर्वेषु कौशलेषु निपुणाः भवन्ति। चतुर्थं, एषा पद्धतिः छात्रकेन्द्रिता अस्ति, यतः छात्राः स्वयमेव सक्रियता भागं गृह्णन्ति। अन्ततः कथावाचनद्वारा संस्कृतमूल्यांकनम् एकः प्रभावी, सरला तथा रोचकः उपायः अस्ति। एतत् न केवलं छात्राणां भाषां ज्ञानं परीक्षते, अपितु तेषाम् आत्मविश्वासम्, अभिव्यक्तिशक्तिं तथा रचनात्मकताम् अपि वर्धयति। अतः शिक्षकेभ्यः एषा विधिः अवश्यं स्वीकरणीया, यत् संस्कृतशिक्षणम् अधिकं प्रभावी भवेत्। धन्यवादः। नमो नमः।